व्यायस्व समेत ते विश्वतः सोमवृष्ण्यं भवावाजस्य संगधे इति क्षीरेण स्नपयामि। क्षीरेण स्नपयामि। दधिक्रावण्णो अकारिशं जिष्णोरस्वस्य वाजिनः सुरभिणो मुखाकरत्प्रण आयुगं शीतार्षत् इति दध्ना स्नपयामि। शुक्रमसि ज्योतिरसि तेजोसि देवो वस्सवितोत्पन्नात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः इति आज्येन स्नपयामि। मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधिः मधुनक्तमतोषसि मधुमत्पाद्यविगं रुजः मधुधौर्यश्च नः पिता मधुमानो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्घावो भवन्तु नः इति मधुना स्नपयामि। स्वादुः पवस्य दिव्याय जन्मने स्वाधुरिन्द्राय स्वहवीतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पतिये मधुमामधाभ्य इति सर्करेण स्नपयामि। यः फलनीर्या फलापुष्पायाश्च पुष्पणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्गहो सः इति फलोदकेन स्नपयामि। फलोदकेन स्नपयामि। अथ शुद्धोदकस्नानम्। आपोहिष्टामयो भवस्तानूर्जे दधातनामहेरणाय चक्षसे यावश्यवतमो रसस्तस्य भाजीयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मथा आवो जनयथा जनः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रतं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं सोर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गीं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च अनियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्तीर्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आधार्याय च लाध्याय च नमः सष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च योजातं प्रपद्यामि सद्योजाताय वै नमो नमः। भवे भवेनाति भवे भवस्वां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमो सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम्। संच मे मयश्च मे प्रियं च मे नुकामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रवणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संहिश्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मृतं च मे यक्ष्मीं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुदीनं च मे ऊर्च मे सुन्दता च मे पयश्च मे रसश्च मे। घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो
शशाङ्कम् आदित्यवर्णं तमसस्वारे सर्वाणि रूपाणि विद्यते नामानि पुत्रादिसंयुगास्ते कश्चित् प्रियतो भूत्वा जुहयादाद्य मनोमिति यः पञ्चदशत्यन्त श्रीकामस्तपदं जपेत् शिवसंकल्पोऽस्तु वैदिक श्री विद्यापीठ मंडप सहितावाय सर्वाभ्यो देवताभ्यो सहित श्री महामाया शिवाचंडिका पंचायत देवता सहित कार्तिक मासोत्सवांगत्वेन आवाहित सर्वाभ्यो देवताभ्यो सहित गणपति सुब्रह्मण्य धर्मशास्त्रा सहित श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर सोम देवताभ्यो नमः इति कर्पूरानंद नीराजनं दर्शयामि आनंद नीराजनानंदं शुद्ध आचमनीयं समर्पयामि नमस्करोमि नमः पार्वतीपतये हर हर महादेव हर शंभो शंकर श्रीमद् रमारमण गोविंदो हरि।